नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुखमृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्ध विधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। प्रत्यक्षस्य अनुमानबाध्यत्वम् इति लघुकायं प्रकरणम् एकं वर्तते। छात्राणां पाठ्यक्रमे तावत् अस्यैव नामान्तरेण निर्देशः कृतः प्रत्यक्षस्य लिङ्गबाध्यत्वम् इति। तत् प्रकरणं यथाशक्ति अद्यैव समापयितुं प्रयत्नः क्रियते, अन्यथा श्वः विषयान्तरमपि द्रष्टव्यं भवेत्। आदौ भूमिकारूपेण किञ्चिदुच्यते। इदं प्रकरणं कथम् आगतम्, एतावत्पर्यन्तं सिद्धौ के विषयाश्चर्चिताः सन्ति। सर्वैः अस्माभिः विदितमेव यत् प्राचीनैः आचार्यैः मिथ्यात्वानुमानानि प्रणीतानि, विमतं मिथ्यादृश्यत्वात् शुक्तिरूप्यवत्, विमतं मिथ्यापरिच्छिन्नत्वात् इत्यादीनि अनुमानानि प्रणीतानि। तत्र आदौ पक्षः कः, पक्षतावच्छेदकं किम्, अनन्तरं साध्यस्य स्वरूपं पञ्चधा निरूपितं, पश्चात् हेतूनां स्वरूपं निरूपितं, सर्वत्रापि न्यायामृतकारैः ये दोषाः आक्षिप्ताः तेषां समाधानं कृतं। हेतुनिरूपणानन्तरं हेत्वाभासप्रकरणम् आरब्धम्। आदौ तावत् सोपाधिकत्वभङ्गः इति एकं प्रकरणमासीत्। ततः परं बाधोद्धारः आरब्धः। प्रत्यक्षबाधोद्धारः, अनुमानबाधोद्धारः, आगमबाधोद्धारः इत्येवं रूपेण अयं ग्रन्थः प्रवर्तते। तत्र प्रत्यक्षबाधोद्धारे इदम् एकम् अवान्तरप्रकरणं वर्तते। जगतः मिथ्यात्वे प्रत्यक्षबाधः इति द्वैतिभिः उच्यते। यतो हि प्रत्यक्षस्य द्वैतसत्यत्वग्राहित्वं वर्तते। भवता वेदान्तिना तु मिथ्यात्वम् अनुमानेन साध्यते, तर्हि प्रत्यक्षस्य अनुमानापेक्षया प्राबल्यं वर्तते। तर्हि द्वयोः प्रमाणयोर्विरोधे प्रबलेन दुर्बलं बाध्यते इति न्यायानुरोधेन प्रत्यक्षस्य इतरापेक्षया प्रबलत्वात् प्रत्यक्षेण अनुमानं बाध्यते इति, मिथ्यात्वानुमाने प्रत्यक्षबाधो वर्तते इत्यादि विचारः प्रचलति। तत्र एकः विचारः अयमपि, सिद्धान्तिभिः अद्वैतिभिः इदमुच्यते यत् सर्वत्रापि प्रत्यक्षस्यैव प्राबल्यम् इति नियमः नास्ति, अनुमानम् अपि प्रत्यक्षस्य बाधकं भवितुम् अर्हति। अनुमानेनापि प्रत्यक्षं बाध्यते। प्रत्यक्षस्य अनुमानबाध्यत्वं वर्तते। तन्निरूपणार्थम् इदं केवलं वेदान्तिभिः प्रतिज्ञातं प्रत्यक्षस्य अनुमानबाध्यत्वं वर्तते
इति तत्र न्यायामृतकाराणां प्रश्नः प्रत्यक्षस्य अनुमानबाध्यत्वम् अङ्गीक्रियते चेत् इमे इमे दोषाः भवन्ति अतः प्रत्यक्षस्य अनुमानबाध्यत्वं न स्वीकर्तव्यम् अनुमानस्यैव प्रत्यक्षबाध्यत्वं स्वीकर्तव्यं प्रत्यक्षेण अनुमानं बाध्यते इति वक्तव्यं तथा च मिथ्यात्वानुमानेन जगति मिथ्यात्वं न सिद्ध्यति इति आशयः वर्तते इदं मया किमर्थम् उक्तम् इत्युक्ते इदं प्रकरणं कस्मिन् सन्दर्भे वर्तते इति प्रत्यक्षबाधोद्धार प्रकरणस्य अवान्तरः विषयः अयं प्रत्यक्षस्य अनुमानबाध्यत्वं वर्तते इति किन्तु अद्वैतिभिः किञ्चित् जागरूकतया वक्तव्यं सर्वत्रापि प्रत्यक्षस्य अनुमानबाध्यत्वं वर्तते इति न आशयः अस्माकं यतोहि वह्नेः औष्ण्यं प्रत्यक्षेण अवगम्यते वह्निः शीतः इति शैत्यानुमितिः अपि कर्तुं शक्यते तर्हि सर्वत्रापि प्रत्यक्षस्य अनुमानबाध्यत्वम् इति यदि उच्येत तर्हि वह्नेः शैत्यम् अनुमानेन साध्यते अनुमानेन प्रत्यक्षं बाध्यते च इति कृत्वा वह्निः शीतः इति प्रमात्मकं ज्ञानं स्यात् अतः सर्वदापि अनुमानं प्रबलं सर्वदापि अनुमानेन प्रत्यक्षं बाध्यते इति न किञ्चित् विचिन्त्य तत्र सिद्धिकारैः प्रयोगः कृतः वर्तते विपक्षबाधकसचिवम् अनुमानम् अपि प्रत्यक्षबाधकम् इति किञ्च इति अस्ति किञ्च इत्यनेन एव अवगन्तव्यं पूर्वतनप्रकरणस्यैव अवान्तरविचारः अयम् अन्यथा नूतनं प्रकरणम् आरभ्यते चेत् किञ्च इति आरम्भः कर्तुं न शक्यते किञ्च विपक्षबाधकसचिवम् अनुमानम् अपि प्रत्यक्षबाधकम् विपक्षबाधकः यः अनुकूलतर्कः तत्सचिवम् अनुमानम् अनुकूलतर्कसहकृतम् अनुमानं प्रत्यक्षापेक्षया प्रबलं भवति अतः विपक्षबाधकसचिवेन अनुमानेन प्रत्यक्षं बाध्यते विपक्षबाधकसचिवम् अनुमानं प्रत्यक्षबाधकम् इति प्रतिज्ञा कृता प्रकृते मिथ्यात्वानुमानं तादृशमेव अनुकूलतर्कसहितं वर्तते कः अनुकूलतर्कः इत्युक्ते प्रपञ्चो यदि मिथ्या न स्यात् तर्हि तस्मिन् दृश्यत्वं न स्यात् कुतः सत्यस्य दृश्यत्वं न सम्भवति इत्यादि अनुकूलतर्कः विस्तरेण निरूप्यते तदर्थम् अन्यदेकं प्रकरणमस्ति अनुकूलतर्कनिरूपणार्थमेव एकं प्रकरणमस्ति तत्र विस्तरेण निरूप्यते इदानीं तु एतावत् चिन्तनीयं मिथ्यात्वानुमाने अनुकूलतर्को वर्तते तर्हि इदम् अनुमानं तर्कसचिवं अनुकूलतर्कसहकृतं वर्तते विपक्षबाधकस्तर्कः सिद्धान्ते अनुकूलतर्को भवति तर्हि विपक्षबाधकः यः अनुकूलतर्कः तत्सचिवम् अनुमानं प्रत्यक्षस्य बाधकम् इति अस्माकं प्रतिज्ञा एतदुपरि न्यायामृतकारैः केचन प्रश्नाः क्रियन्ते अनुमानं यदि प्रत्यक्षबाधकं स्यात् तर्हि मीमांसा विरोधो भवति इति महानेकः आक्षेपः अनुमानं प्रत्यक्षस्य बाधकम् इति अङ्गीक्रियते चेत् अनुमानं प्रत्यक्षस्य बाधकम् इति अङ्गीक्रियते चेत् मीमांसा विरोधः उद्भाव्यते न्यायामृतकारैः येषाम् अर्थसङ्ग्रहः अवगतः अस्ति तेषाम् इदं सुलभम् एव स्थलत्रयं प्रदर्श्य न्यायामृतकारैः मीमांसा विरोधोद्भावनं क्रियते पश्यन्तु स्थलत्रयं किम् इत्युक्ते क्रमेण वदामि कथमत्र चिन्तनं कर्तव्यमस्ति इति औदुम्बरीं स्पृष्ट्वा उद्गायेत् इति एका श्रुतिः वर्तते औदुम्बरी सर्वा वेष्टयितव्या इति स्मृतिः वर्तते पश्यन्तु अस्माभिः अत्र यत् ज्ञातव्यमस्ति तावन्मात्रं मया उच्यते औदुम्बरीं स्पृष्ट्वा उद्गायेत् इति श्रुतिः वर्तते औदुम्बरी सर्वा वेष्टयितव्या इति स्मृतिः वर्तते श्रुत्या किं विहितम्
स्पर्शं कृत्वा उद्गानं कर्तव्यम् इति श्रुतेः अर्थः। स्पृष्ट्वा उद्गायेत्, स्पर्शपुरस्सरम् उद्गानं विहितम् अस्ति श्रुत्या। स्मृत्या किमुच्यते? औदुम्बरी वेष्टयितव्या इत्युक्ते वस्त्रेण आच्छादनीया इति उच्यते। इत्युक्ते इदानीम् औदुम्बरीं स्पृष्ट्वा उद्गानं कदा कर्तुं शक्यते? यदि वस्त्रेण औदुम्बरी आच्छादिता वर्तते तर्हि कर्तुं न शक्यते। तर्हि अत्र श्रुत्या अन्यः अर्थः बोध्यते, स्मृत्या अन्यः अर्थः बोध्यते। तर्हि श्रुतिस्मृत्योः विरोधः आयाति। तत्र मीमांसकानां सिद्धान्तो वर्तते, श्रुतिस्मृत्योः परस्परं विरोधे श्रुतिरेव बलीयसी। श्रुत्या स्मृतेः बाधः कर्तव्यः, श्रुतिबाध्यत्वं स्मृतौ वर्तते। अतः औदुम्बरी सर्वा वेष्टयितव्या इति स्मृतेः औदुम्बरीं स्पृष्ट्वा उद्गायेत् इति प्रत्यक्षश्रुत्या बाधः क्रियते इति मीमांसकैरुक्तम्। पश्यन्तु, अस्माकं वेदान्तसूत्रकारैः भगवद्भिः बादरायणाचार्यैः बहूनि सूत्राणि प्रणीतानि। तत्र एतादृशाः प्रयोगाः उपलभ्यन्ते, प्रत्यक्षानुमानाभ्याम् इति। बहुत्र प्रत्यक्षानुमानाभ्याम् इत्यस्य अर्थवर्णनावसरे भगवत्पादैः इत्थमर्थः उच्यते, प्रत्यक्षं श्रुतिः, अनुमानं स्मृतिः। प्रत्यक्षम् इत्यनेन श्रुतिवाक्यं विवक्षितम्, अनुमानम् इत्यनेन स्मृतिवाक्यं विवक्षितम्। इदानीं पश्यन्तु, मीमांसकैः किमुक्तं? श्रुत्या स्मृतेर्बाधो भवति। न्यायामृतकारैः किमुच्यते? प्रत्यक्षेण अनुमानस्य बाधो भवति इति। यदि अद्वैतिना उच्येत अनुमानेन प्रत्यक्षस्य बाधो भवति, तर्हि एतादृशमीमांसायाः विरोधः स्यात्। मीमांसकैस्तु श्रुत्या स्मृतेर्बाधः इति उक्तः। इत्युक्ते प्रत्यक्षेण, श्रुतिस्तु प्रत्यक्षा इत्युक्ते उपलभ्यमान वेदे विद्यमानं वाक्यमिदं। स्मृतिः वर्तते, किन्तु स्मृतेः मूलभूता श्रुतिस्तु अनुमेया वर्तते। तत्र मीमांसकानाम् अयं सिद्धान्तः अस्ति, विरोधे त्वनपेक्षं स्यात् असति ह्यनुमानम् इति। स्मृतेः यदि श्रुतिविरोधः भवति तर्हि स्मृतेः अपेक्षा नास्ति, विरोधे तु अनपेक्षं स्यात् स्मरणम्। यदि विरोधो नास्ति, काचित् स्मृतिः उपलभ्यते। स्मृत्यर्थः श्रुत्यविरुद्धो वर्तते, श्रुत्या सह कोऽपि विरोधो नास्ति। तर्हि तादृशस्थले स्मृत्या श्रुतिः अनुमीयते। इदमस्माभिः तर्कसङ्ग्रहादौ मङ्गलवादः यदा पठ्यते तदानीं चिन्तितमस्ति। मङ्गलस्य समाप्तिसाधनत्वं कथम् इत्युक्ते शिष्टाचारानुमितश्रुतिः तत्र प्रमाणमिति। शिष्टाः तत् कुर्वन्ति, शिष्टास्तु श्रुत्यनुसारिणः सन्ति, तर्हि तादृशस्थले श्रुतिः कल्प्यते। समाप्तिकामो मङ्गलमाचरेत् इति विचारो वर्तते। तद्वत् प्रकृते किं जातम् इत्युक्ते मीमांसकानाम् अयं सिद्धान्तः, स्मृतिः यदि श्रुतिविरुद्धा तर्हि सा नापेक्षिता, अनपेक्षणीया इत्युक्ते तस्याः अप्रामाण्यं वक्तव्यम्। यदि स्मृतिविरोधो, यदि स्मृतेः श्रुतिविरोधो नास्ति तर्हि अनुमानेन श्रुतिः कल्पनीया। तर्हि स्मृतौ अनुमानशब्दः तैः गौण्यावृत्त्या प्रयुज्यते, श्रुतौ प्रत्यक्षशब्दः अपि गौण्यावृत्त्या प्रयुज्यते। तर्हि प्रत्यक्षानुमानाभ्याम् इति बहुत्र शारीरकमीमांसाशास्त्रे, जैमिनीयमीमांसाशास्त्रे च प्रत्यक्षानुमानाभ्याम् इति सर्वत्र इति मया न उच्यते, कुत्रचित् प्रत्यक्षपदं श्रुतिपरम्, अनुमानपदं स्मृतिपरं च वर्तते। इदानीं पश्यन्तु, क्रमः कथं? वेदान्तिना किमुक्तं? प्रत्यक्षं अनुमानेन बाध्यते, अनुमानं प्रत्यक्षस्य बाधकं वर्तते। इदं श्रुत्वा मीमांसा विरोधः उद्भाव्यते न्यायामृतकारैः। कथं? तर्हि एतादृशस्थले अनुमानेन प्रत्यक्षस्य बाधः क्रियते इत्युक्ते स्मृत्या श्रुतेः बाधः स्यात्। स्मृत्या किमुक्तं? वेष्टनं विहितम्, औदुम्बरी सर्वा वेष्टयितव्या, आच्छादनीया इति उक्तं। श्रुत्या किमुक्तं? औदुम्बरीं स्पृष्ट्वा उद्गायेत् इति। किन्तु अनुमानं प्रबलं किल? तर्हि स्मृत्या श्रुतेर्बाधः स्यात्, तर्हि मीमांसा विरोधः आयाति इति एकं स्थलम्। द्वितीयं स्थलमपि अर्थसङ्ग्रहे अस्त्येव। किमित्युक्ते ऐन्द्रियागार्हपत्यमुपतिष्ठते कदाचन स्तरीरसि नेन्द्रसश्चसि दाशुषे इति स्थलम्। तत्र विनियोगविधेः सहकारिभूतानि षट् प्रमाणानि श्रुतिलिङ्गादीनि
तत्र लिंगम श्रुत्यपेक्षया दुर्बलम, श्रुतिस्तु निरपेक्षोरवश्रुतिः, लिंगम तु शब्द सामर्थ्यम लिंगम, लिंगम विनियोजकम चेत श्रुतिम कल्पयित्वा विनियोजकम, श्रुतिस्तु साक्षात् विनियोजिका इति मीमांसकानां मर्यादा। तर्हि श्रुतिः सर्व प्रमाणापेक्षया बलवती, तर्हि श्रुत्या लिंगस्य बाधः कर्तव्यः इति। इदानीं प्रकृतस्थले किमस्ति, ऐन्द्री ऋक् इति काचन ऋक् वर्तते, कदाचन स्तरीरसि नेन्द्रषष्ठसि दाशुषे इति या ऋक्, तस्याः ऋचः ऐन्द्री इति नाम। तर्हि ऐन्द्रियाः ऋचः क्व विनियोगः इति जिज्ञासायां तां ऋचं पश्यन्तु, कदाचन स्तरीरसि नेन्द्रषष्ठसि दाशुषे, तर्हि इन्द्रप्रकाशन सामर्थ्यम् अस्यां ऋचि वर्तते, इन्द्रप्रकाशकत्वं वर्तते, तर्हि सामर्थ्यम् इन्द्रप्रकाशन सामर्थ्यं वर्तते इति कृत्वा अस्याः ऋचः लिङ्गप्रमाणेन इन्द्र उपस्थानाङ्गत्वम् इति निर्णेतुं शक्यते। किन्तु अपरा काचित् साक्षात् विनियोजक श्रुतिः वर्तते, ऐन्द्रिया गार्हपत्यम् उपतिष्ठते इति वर्तते। तर्हि ऐन्द्रियाः ऋचः गार्हपत्योपस्थानाङ्गत्वं श्रुत्या लभ्यते, ऐन्द्रियाः ऋचः इन्द्रोपस्थानाङ्गत्वं लिङ्गेन लभ्यते। श्रुतिस्तु प्रत्यक्षश्रुतिः साक्षात् विनियोजकः शब्दः, लिंगम इत्युक्ते अनुमानस्थानीयं, लिंगेन श्रुतिः कल्पनीया पश्चात् विनियोगः कर्तव्यः इति एकं स्टेप् अधिकं वर्तते। तर्हि किं जातम्, अनुमानेन प्रत्यक्षस्य बाधो भवति चेत् एतादृशस्थले लिंगेन श्रुतेः बाधः स्यात्। तर्हि ऐन्द्रियाः ऋचः गार्हपत्योपस्थानाङ्गत्वं न स्यात्, किन्तु इन्द्र उपस्थानाङ्गत्वं स्यात्। यतोहि अनुमानं खलु प्रत्यक्षापेक्षया प्रबलं, तर्हि अत्रापि लिंगं श्रुत्यपेक्षया प्रबलं भविष्यति इति द्वितीयं स्थलम्। तृतीयं स्थलम् अपि अर्थसंग्रहे अस्ति एव। किमित्युक्ते शरमयं बर्हिर्भवति कौशं बर्हिः इति स्थलं, प्रकृतिवद् विकृतिः कर्तव्या इति अस्माभिः श्रुतं स्यात्। किञ्चित् कर्म प्रकृतिः इत्युच्यते, यत्र समग्राङ्गोपदेशः सा प्रकृतिः, विकृतिस्तु समग्राङ्गोपदेशः नास्ति, प्रकृतौ यानि अङ्गानि तानि अङ्गानि विकृतौ अपि अनुष्ठेयानि। तत्र किं प्रमाणम् इत्युक्ते प्रकृतिवद् विकृतिः कर्तव्या इति अतिदेशः, प्रकृतौ यदस्ति तस्यैव विकृतौ अतिदेशः कर्तव्यः इति स्थितिः वर्तते। इदानीं प्रकृते अस्माकं तत्र वैदिकं कर्म किं चलति इति नापेक्षितं, प्रकृते अस्माकं विवक्षितः अंशः कः इत्युक्ते किञ्चित् कश्चित् विकृतियागो वर्तते, तस्मिन् प्रकरणे यस्मिन् प्रकरणे तस्य विकृतियागस्य वर्णनं चलति तत्र एतादृशं वाक्यम् आगतं, शरमयं बर्हिर्भवति, बर्हिः इत्युक्ते दर्भमुष्टिविशेषः, शरमयं भवति इति तत्र वाक्यम् आगतं। किन्तु अयं विकृतियागः, प्रकृतौ तु उक्तमस्ति कौशं बर्हिः इति, कुशमयं बर्हिः कौशं बर्हिः इति प्रकृतिः अस्ति। तर्हि प्रकृतिवद् विकृतिः कर्तव्या इति अतिदेशेन विकृतौ अपि कुशमयं बर्हिः प्राप्नोति, किन्तु साक्षात् वाक्यं वर्तते शरमयं बर्हिः इति। इदानीं विरोधः आगतः, एकः उपदेशः अस्ति, एकः अतिदेशः अस्ति। शरमयं बर्हिर्भवति इति उपदेशः, कौशं बर्हिः इति अतिदेशात् प्राप्तः अंशः। तर्हि इदानीं किं क्रियतां, विरोधः अस्ति। तादृशस्थले मीमांसकैः निर्णीतम्, अतिदेशेन प्राप्यते इत्युक्ते सादृश्यम् अस्ति इति कृत्वा अतिदेशेन प्राप्यते तदनुमानम्। अत्र साक्षात् वाक्यं वर्तते खलु, उपदेशवाक्यमस्ति शरमयं बर्हिः इति, तर्हि उपदेशेन अतिदेशस्य बाधः भवति, प्रत्याम्नानात् बाधः इति मीमांसकैः व्यवह्रियते। तर्हि उपदेशेन अतिदेशस्य बाधो भवति इति मीमांसकानां सिद्धान्तः। किन्तु इदानीम् उपदेशः प्रत्यक्षस्थानीयः, अतिदेशस्तु अनुमानस्थानीयः। तर्हि यदि अनुमानं प्रत्यक्षापेक्षया प्रबलं स्यात् तर्हि उपदेशेन अतिदेशस्य बाधो भवति इति यः मीमांसकानां सिद्धान्तः, तस्य सिद्धान्तस्य विरोधः स्यात्। अतिदेशेनैव उपदिष्टस्य बाधो भवेत् इति एवं रूपेण स्थलत्रयं प्रदर्श्य सर्वा मीमांसा उन्मृदिता स्यादिति न्यायामृतकारैः आपाद्यते। इत्युक्ते मीमांसाशास्त्रविरोधः पदे पदे आयाति। यदि अनुमानेन प्रत्यक्षस्य बाधा इति त्वया स्वीक्रियते तर्हि मीमांसा विरोधः पदे पदे आयाति, सर्वा मीमांसा उन्मृदिता स्यात्। आस्तिकैस्तु मीमांसाशास्त्रस्य प्रामाण्यं रक्षणीयं,
अतः प्रत्यक्षस्यैव प्राबल्यं संरक्षणीयम् अनुमानस्य दौर्बल्यं भवतु इति आशयेन अयं प्रश्नः वर्तते। वस्तुतः प्रश्नः अत्यन्तम् असमीचीनः वर्तते। तत्र प्रत्यक्षेण अनुमानस्य बाधो भवति न वा इति चर्चा। अत्र श्रुतिलिङ्गयोः चर्चा नास्ति, श्रुतिस्मृत्योः चर्चा नास्ति। इत्युक्ते एतादृशं प्रतिज्ञावाक्यम् उक्त्वा यद्ययं प्रश्नः क्रियते तर्हि किं विवक्षितमिति नावगन्तुं शक्यते। वेदान्तिभिः इदम् उक्तं वा श्रुत्या स्मृतेर्बाधो भवति वा स्मृतेः श्रुत्या बाधो भवति वा इति किमपि न उक्तं। श्रुतिः नाम प्रत्यक्षं वाक्यं वचनं वर्तते, स्मृतिस्तु श्रुतिं कल्पयति इत्यादिकं किञ्चित् स्वीकृत्य स्मृतिः नाम अनुमानं, श्रुतिः नाम प्रत्यक्षम्, एकम् उपदेशवाक्यम् एकम् अतिदेशवाक्यम् इत्यादि किञ्चित् कल्पयित्वा प्रश्नः कृतः अस्ति। प्रश्नः समीचीनः नास्ति। आदौ प्रश्नस्य तत्र अनुवादपुरस्सरम् अनन्तरं तत्र सिद्धान्तभागं प्रति गच्छामः। किञ्च विपक्षबाधकसचिवम् अनुमानमपि प्रत्यक्षबाधकम्। पश्यन्तु, ज्ञात्वा शब्दप्रयोगः आचार्यैः कृतः, केवलम् अनुमानं प्रत्यक्षबाधकमिति न, विपक्षबाधकसचिवं तर्कसहकृतम् अनुमानम्, अनुकूलतर्कसहकृतम् अनुमानम् अपि प्रत्यक्षस्य बाधकं। प्रकृते मिथ्यात्वानुमानं तादृशम् इति पश्चात् विस्तरेण निरूप्यते एव। एतदुपरि प्रश्नः, ननु एवमपि इति अस्ति, अपिकारस्य तत्र प्रयोजनं नास्ति, तद् कुण्डलितः पाठः सः। ननु एवम् इति पर्याप्तम् इति गुरुचरणैः उक्तम्। ननु एवम् औदुम्बरीं स्पृष्ट्वा उद्गायेत्, ऐन्द्रियागारः पत्यमुपतिष्ठते, शरमयं बर्हिर्भवति इति श्रुतित्रयग्राहि प्रत्यक्षम् यथाक्रमम् औदुम्बरी सर्वावेष्टयितव्या इति स्मृतिरूपेण सर्ववेष्टन श्रुत्यनुमानेन, कदाचन स्तरीरसि नेन्द्रसश्चसि दाशुषे इति मंत्र सामर्थ्य लक्षणेन इंद्रशेषत्व श्रुत्यनुमानेन, चोदनालिंगरूपेण कुशश्रुत्यनुमानेन च बाध्यते इति सर्वामीमांसा उन्मृदिता स्यात् इति प्रश्नः। इति चेत् न वैषम्यात् किमिदम् आपाद्यते, प्रथमतः किम् आपाद्यते इति स्पष्टं कर्तव्यम्। अत्र कीदृशः प्रश्नः वर्तते, एतादृशश्रुतित्रयं वर्तते इति प्रत्यक्षेण बोधितम्। इदानीं श्रुतित्रयग्राहि प्रत्यक्षम् इत्यस्य कोऽर्थः, श्रुतित्रयं वर्तते इति अस्माभिः प्रत्यक्षप्रमाणेन अवगतम्, श्रवणेन्द्रियेण अस्माभिः अवगतम् एतादृशं श्रुतित्रयं वर्तते इति। तर्हि श्रुतित्रयं नास्ति इति अनुमानेन उक्तं वा? अनुमानेन श्रुतित्रयग्राहि प्रत्यक्षस्य बाधः क्रियते। अस्य कोऽर्थः, प्रत्यक्षेण यद् गृहीतं तस्य विपरीतः अर्थः उच्यते इति। प्रत्यक्षेण किं गृहीतम्, एतादृशं श्रुतित्रयं वर्तते इति गृहीतम्। अनुमानेन तद्विरोधः कृतो वा? अनुमानेन इदम् उक्तं वा श्रुतित्रयं न वर्तते, श्रुतित्रयं न वर्तते इति अनुमानेन न बोधितं। तर्हि कथं श्रुतित्रयग्राहि प्रत्यक्षस्य अनुमानेन सह विरोधोऽपि कथमिति इति प्रथमतः प्रश्नः अस्ति। तथा हि किमिदम् आपाद्यते, भवता किम् आपाद्यते इति किञ्चित् उच्यताम्। श्रुतित्रयग्राहि प्रत्यक्षम् अनुमानैः बाध्यते इति वा, प्रत्यक्षविषयीभूत श्रुतित्रयम् इति वा? अनुमानेन कस्य बाधः क्रियते, श्रुतित्रयग्राहि प्रत्यक्षस्य बाधः क्रियते वा? इत्युक्ते श्रोत्रेन्द्रियजन्य प्रत्यक्षस्य अनुमानेन बाधः क्रियते वा, अथवा प्रत्यक्षविषयीभूतं यत् श्रुतित्रयं तस्यैव अनुमानेन बाधः क्रियते वा? किं भवता विवक्षितम् इति वक्तव्यम्। न आद्यः इत्युक्ते श्रुतित्रयग्राहि प्रत्यक्षम् अनुमानैः बाध्यते इति भवता आपादयितुं न शक्यते। कुतः, नाद्यः विरोधाभावेन तद्बाध्यबाधकभावस्य शास्त्रार्थत्वाभावात् भोः अत्र श्रुतित्रयं वर्तते इति प्रत्यक्षप्रमाणेन अवगतं, प्रपञ्चो मिथ्या इति अनुमानप्रमाणेन अवगतम्। अत्र कः विरोधः अस्ति? अस्माभिः तथा उक्तं वा, श्रुतित्रयं नैव वर्तते इति उक्तं वा अनेन अनुमानेन? विरोधः एव नास्ति। भवता यदुक्तं विरोधः अस्ति, मीमांसायाः उन्मर्दनं स्यात् इति, तत्सर्वं नास्ति। विरोधाभावेन तद्बाध्यबाधकभावस्य शास्त्रार्थत्व अभावात्, प्रकृते शास्त्रार्थः एतादृशश्रुतित्रयग्राहि प्रत्यक्षम् अप्रमाणमिति वा, श्रुतित्रयं न वर्तते इति वा इति न। अयं शास्त्रस्य विषयः एव न। श्रुतिस्मृत्योः खलु तत्र बलाबलविचारः चलति।
श्रुतिलिङ्गयोः बलाबलविचारः अस्ति, उपदेश अतिदेशयोः बलाबलविचारः अस्ति, श्रुतित्रयग्राहि प्रत्यक्षम् अनुमानेन बाध्यते इति प्रकृते मीमांसकैः चिन्तितम् अस्ति वा? यत् तैः तत् चिन्तितम् अस्माभिः तद्विरुद्धं किमपि उक्तं तथा नास्ति एव। विरोधाभावेन तद्बाध्यबाधकभावस्य शास्त्रार्थत्वाभावात् अस्माभिः अनभ्युपगमाच्च अस्माभिः इदं नैव उक्तं श्रुतित्रयं न वर्तते इति न उक्तं। श्रुतित्रयं वर्ततां, तस्य बलवत्वमपि वर्ततां, तदस्माभिः न उक्तम्, अस्माभिः अनभ्युपगमाच्च। तथापि तथापि अनुक्तोपालम्भमात्रत्वे निरनुयोज्य अनुयोगापत्तेः इदमेकं निग्रहस्थानं। किमित्युक्ते यत् अस्माभिः न उक्तं तत् त्वया उक्तम् इति मत्वा यदि दूषणं क्रियते तर्हि निरनुयोज्य अनुयोगः इति निग्रहस्थानं। यन्मया नोक्तं, यः दोषः मया न कृतः तादृशो दोषस्त्वया कृतः, दूषणाभावेऽपि दूषणकथनम् इदमेकं निग्रहस्थानम्। अस्माभिः एतादृशं श्रुतित्रयं वर्तते वा न वर्तते वा इति विषये वयम् उदासीनाः, वेदान्तिना तद्विषये किमपि न भाषितमेव इति। नाद्यः विरोधाभावेन तद्बाध्यबाधकभावस्य शास्त्रार्थत्व अभावात् इत्युक्ते प्रकृतशास्त्रार्थत्व अभावात् प्रकृते सः विचारः न चलति। तत्र श्रुतेः स्मृतिबाधकत्वमस्ति न वा इति अन्यः विचारः, सः मीमांसकैः क्रियते एव। इदानीं प्रकृते अस्माकं शास्त्रार्थः अस्मिन् विषये नास्ति। अस्माभिः अनभ्युपगमाच्च अनुक्त उपालम्भमात्रत्वे निरनुयोज्य अनुयोगापत्तेः। अत एव न द्वितीयः। द्वितीयः कः इत्युक्ते प्रत्यक्ष विषयीभूत श्रुतित्रयम् अनुमानेन बाध्यते। भोः प्रत्यक्ष विषयीभूत श्रुतित्रयम् इदानीं श्रुतिः अनुमानेन बाध्यते इति आगतम्। एतावत्पर्यन्तं श्रुतिविषयकं प्रत्यक्षम् अनुमानेन बाध्यते इति प्रथमः विकल्पः आसीत्। इदानीं वैलक्षण्यम् अवगच्छन्तु। श्रुतिविषयक प्रत्यक्षम् अनुमानेन बाध्यते इति विचारो वा प्रत्यक्ष विषयीभूत श्रुतित्रयम् अनुमानेन बाध्यते इति विचारो वा? प्रथमपक्षः जातः। इदानीं द्वितीयपक्षः कः? प्रत्यक्ष विषयीभूत श्रुतित्रयम् अनुमानेन बाध्यते इति द्वितीयः पक्षः अस्ति। तत्र किं चिन्तनीयम्? अद्वैतिना मया किम् उक्तमिति सम्यक् स्मरन्तु। प्रत्यक्षम् अनुमानबाध्यम् इति अस्माभिरुक्तम्। मीमांसाशास्त्रे किमुक्तं? प्रत्यक्ष श्रुतित्रयस्य स्मृतिबाधकत्वं वा अनुमानबाधकत्वं वर्तते इति। अनयोः कः सम्बन्धः? मया किमुक्तं? प्रत्यक्षम् अनुमानबाध्यम् इति। मीमांसाशास्त्रे किमुक्तं? श्रुतित्रयम् अनुमानस्य बाधकमिति। इदानीं प्रकृते तयोः कः सम्बन्धः अस्ति? मया किमपि एतद्विषये नैव भाषितमस्ति। अत एव न द्वितीयः। अत एव न द्वितीयः इत्युक्ते पुनः निरनुयोज्य अनुयोगापत्तिः एव अस्ति। यन्मया न उक्तं तदेव त्वया उक्तमिति आपादनं क्रियते चेत् कथम्? अत एव न द्वितीयः। प्रत्यक्ष विषयीभूत श्रुतित्रयस्य लिङ्गबाधकत्वपरेऽपि शास्त्रे प्रत्यक्षस्य लिङ्गबाध्यत्वे विरोधाभावात् इदं मया उक्तं। प्रत्यक्षस्य लिङ्गबाध्यत्वं वर्तते इति मया उक्तं। प्रत्यक्ष विषयीभूत श्रुतित्रयस्य लिङ्गबाधकत्वं वर्तते इति तत्र मीमांसाशास्त्रे उक्तम्। अनयोः कः सम्बन्धः? न हि शब्दप्रत्यक्षयोः ऐक्यमस्ति। मया प्रत्यक्षम् अनुमानबाध्यमिति उक्तम्। मीमांसाशास्त्रे श्रुत्या अनुमानं बाध्यते इति उक्तं। शब्दप्रत्यक्षयोः किम् ऐक्यमस्ति वा? यद्भवता इदम् आपादितं न हि शब्दप्रत्यक्षयोः ऐक्यमस्ति। किञ्च इदं जातं शब्दस्य च सर्वप्रमाणापेक्षया बलवत्वम् अवोचाम। प्राबल्यम् आगमस्यैव जात्या तेषु त्रिषु स्मृतम् इति वचनं वर्तते। प्राबल्यम् आगमस्यैव जात्या तेषु त्रिषु स्मृतम्। तेषु त्रिषु प्रत्यक्ष अनुमान आगमेषु जात्या प्राबल्यं कस्य? स्वाभाविकं प्राबल्यं कस्य? आगमस्यैव। वस्तुतः तद्वाक्यं पूर्वस्मिन् प्रकरणे आगतमस्ति। पूर्वस्मिन् कस्मिन् प्रकरणे आगतम् इत्युक्ते जात्युपक्रमादिन्यायैः प्रत्यक्ष प्राबल्य निरासः इति प्रकरणे जात्या प्रत्यक्षस्य प्राबल्यम् इति पूर्वपक्षः तत् खण्डयित्वा सिद्धान्तिभिः इदं वाक्यम् उपजीव्य इदं प्रतिपादितं यत् प्राबल्यम् आगमस्यैव जात्या तेषु त्रिषु स्मृतम् इति। शब्दस्य च सर्वप्रमाणापेक्षया बलवत्वम् अवोचाम इति। तस्मात्
मौढ्यमात्रम् एतन्मीमांसा विरोधोद्भावनम्। मोहवशात् एतादृशः प्रश्नः कृतः। वस्तुतः यादृशम् उदाहरणं मीमांसा शास्त्रीयं भवता पूर्वपक्षिणा उपन्यस्तं तेन सह मया उक्तस्य वचनस्य कोऽपि विरोधो नास्ति। तर्हि मोहवशात् मौढ्यमात्रम् एतत् भ्रान्तिः आसीत् इति कृत्वा एतादृशः मीमांसा विरोधः उद्भावितः इति एकः अंशः जातः। आगमस्य प्रत्यक्ष प्रमाणात् बलवत्वम् अस्ति, तर्हि वह्नि शीतम् हाँ, यदि तद् श्रुति। अग्रिमः प्रश्नः स एव। अग्रिमः प्रश्नः एव सः। ननु प्रत्यक्षस्य लिङ्गबाध्यत्वे वह्न्यौष्ण्यप्रत्यक्षम् शैत्यानुमानस्य आत्मस्थायित्वप्रत्यभिज्ञानञ्च क्षणिकत्वानुमानस्य बाधकं न स्यात्। प्रत्युत अनुमानमेव तयोर्बाधकं स्यात्। अनुमानस्य प्रत्यक्षापेक्षया प्राबल्यं वर्तते चेत् वह्निशैत्यानुमानं वह्नि औष्ण्य प्रत्यक्षापेक्षया बलवत् प्रत्यक्षस्य बाधं कुर्यात्। एवमेव द्वितीयम् उदाहरणं किम्? आत्मस्थायित्व प्रत्यभिज्ञानं प्रत्यक्षज्ञानं वर्तते, किन्तु बौद्धैः तत्र अनुमानं क्रियते आत्मा क्षणिकः इति। तर्हि अनुमानस्य प्रत्यक्षापेक्षया प्राबल्यं चेत् आत्मनः स्थायित्वं प्रत्यक्षसिद्धम्, आत्मनः क्षणिकत्वम् अनुमानेन उच्यते। तर्हि अनुमानस्य बलवत्वं स्वीक्रियते चेत् कथं वक्तुं शक्यते इति क्लेशः। पश्यन्तु, वह्न्यौष्ण्यप्रत्यक्षं त्वाच प्रत्यक्षं वर्तते। वह्निः उष्णः इति त्वगिन्द्रियेण अवगन्तुं शक्यते। शैत्यानुमानं कीदृशम् इत्युक्ते वह्निः शीतः, वह्नि जल अन्यतरत्वात् जलवत् इति। अत्र प्रत्यक्षबाधं विहाय अन्यः कोऽपि दोषो नास्ति। वह्निः शीतः, वह्नि जल अन्यतरत्वात् जलवत्। वह्नि जल अन्यतरत्वं जले वर्तते, शैत्यम् अपि जले वर्तते। तर्हि जले मया व्याप्तिः गृहीता, वह्नौ शैत्यम् अनुमितं। वह्निः शीतः, वह्नि जल अन्यतरत्वात् जलवत् इति वह्नि शैत्यानुमानम्। वह्नेः औष्ण्यं तु प्रत्यक्षसिद्धम्। इदानीम् अनुमानस्य प्रत्यक्षापेक्षया बलवत्वं स्वीक्रियते चेत् वह्नेः शैत्यमेव प्रमाणसिद्धं स्यात्, वह्नेः औष्ण्यस्य का गतिः इति प्रश्नः। द्वितीयं स्थलं किम्? आत्मस्थायित्व प्रत्यभिज्ञानं वर्तते। योऽहं बाल्ये पितरौ अन्वभूवं सोऽहम् इदानीं स्थावरे प्रणप्तॄन् अनुभवामि इति आत्मनः प्रत्यभिज्ञा विषयत्वं वर्तते। तर्हि आत्मनः स्थायित्वम् अवगन्तुं शक्यते। बाल्यं स्थाविरम् इत्यनेन शरीरं परिणमते चेदपि अहं तु स एव इति अवगन्तुं शक्यते। तर्हि आत्मस्थायित्वं प्रत्यक्षसिद्धं, किन्तु बौद्धैः तु आत्मनः क्षणिकत्वम् अनुमीयते। आत्मा क्षणिकः सत्त्वात् तेषाम् एका प्रसिद्धा व्याप्तिः वर्तते, यत् सत् तत् क्षणिकम्। आत्मा सन् अतः आत्मनः क्षणिकत्वमिति। यत् सत् तत् क्षणिकम् इति व्याप्त्या आत्मनः क्षणिकत्वं बौद्धैः अनुमीयते। किन्तु इदानीं भवदुक्तप्रकारेण अनुमानस्य प्रत्यक्षापेक्षया बलवत्वं यदि स्यात् तर्हि इदानीम् आत्मनः क्षणिकत्वम् एव सिद्ध्येत्। आत्मनः स्थायित्वं प्रत्यभिज्ञया यदुक्तं तत्तु बाधितं भवेत् इति प्रश्नः अस्ति न्यायामृतकाराणां। ननु प्रत्यक्षस्य लिङ्गबाध्यत्वे वह्न्यौष्ण्यप्रत्यक्षं शैत्यानुमानस्य बाधकं न स्यादिति। वह्न्यौष्ण्यप्रत्यक्षं शैत्यानुमानस्य बाधकं न स्यात्, किन्तु वह्न्यौष्ण्यप्रत्यक्षं शैत्यानुमानस्य बाधकमिति त्वयापि वक्तव्यं, मयापि वक्तव्यं, सर्वैरपि वक्तव्यमिति स्थितिः। किन्तु इदानीं भवता यदुक्तं तदनुसारेण वह्न्यौष्ण्यप्रत्यक्षं शैत्यानुमानस्य बाधकं न स्यात्। एवमेव आत्मस्थायित्वप्रत्यभिज्ञानं क्षणिकत्वानुमानस्य बाधकं न स्यात्। किं तर्हि स्यात्? प्रत्युत अनुमानमेव तयोर्बाधकं स्यात् इति आक्षेपः। समाधानं वस्तुतः सम्यक् स्मर्तव्यम्। अतः एव मया आदौ अपि उक्तम्, अनुमानं सर्वदा प्रत्यक्षस्य बाधकम् इति नोच्यते। तर्कसहकृतमनुमानमेव, अनुकूलतर्कसहकृतमनुमानमेव प्रत्यक्षापेक्षया बलवत्। अनुकूलतर्को नास्ति चेत् अनुमानस्य प्राबल्यं नास्ति। तदेव अत्र उत्तरम् उच्यते। प्रकृते वह्न्यौष्ण्यप्रत्यक्षस्य बलं सम्पादयितुं किञ्चित् सहकारी वर्तते। आत्मस्थायित्वप्रत्यभिज्ञानस्य बलं सम्पादयितुं सहकारी किञ्चित् वर्तते। किमित्युक्ते अर्थक्रियासंवादः प्रत्यक्षस्य अनुकूलः।
वह्निः उष्णः इति प्रत्यक्षप्रमाणेन अवगतं, वह्निः शीतः इति अनुमानेन अवगतम् इति चिन्त्यताम्। तर्हि गत्वा पश्यन्तु, स्पर्शं कृत्वा शैत्यमनुभूयते वा औष्ण्यमनुभूयते वा? अर्थक्रियासंवादः कस्य भवति? अर्थक्रियासंवादसहकृतं प्रत्यक्षमेव खलु भवति। तर्हि तादृशस्थले सहकारी समीचीनम् एकं लब्धम् इति कृत्वा प्रत्यक्षस्यैव बलं वर्तते। एवमेव आत्मनः स्थायित्वे श्रुतिः वर्तते। तर्हि श्रुतिसहकृतं प्रत्यभिज्ञानं क्षणिकत्वानुमानापेक्षया बलवद्वर्तते। तर्हि यदा प्रमाणयोः बलाबलविचारः क्रियते तदानीं यत्किञ्चित् प्रमाणसहकृतम् इतरत् प्रमाणं बलवद्भवति इति न्यायानुरोधेन प्रकृतेऽपि व्यवस्था भवितुम् अर्हति इति सिद्धिकारैः उत्तरम् उच्यते। ननु प्रत्यक्षस्य लिङ्गबाध्यत्वे वह्न्यौष्ण्यप्रत्यक्षं शैत्यानुमानस्य आत्मस्थायित्वप्रत्यभिज्ञानं च क्षणिकत्वानुमानस्य बाधकं न स्यात्। प्रत्युत अनुमानमेव तयोर्बाधकं स्यात् इति चेन्न अर्थक्रियासंवादेन श्रुत्यनुग्रहेण च तत्र प्रत्यक्षयोः प्राबल्येन अनुमानबाधकत्वात्। यथाक्रमम् अन्वयः अर्थक्रियासंवादः वह्न्यौष्ण्यप्रत्यक्षस्य बलम् आदधाति, श्रुत्यनुग्रहेण च आत्मस्थायित्वप्रत्यभिज्ञानस्य प्राबल्यम् आयाति। तर्हि तादृशस्थले प्रत्यक्षस्य सहकारिबलप्रयुक्तबलवत्वं वर्तते। अतः तादृशस्थले प्रत्यक्षेणैव अनुमानस्य बाधः क्रियते। तर्हि यदा अस्माभिरुच्यते अनुमानेन प्रत्यक्षस्य बाधो भवति, तत्र प्रत्यक्षं नाम किम्? अपरीक्षितप्रत्यक्षम्। यतोहि परीक्षितत्वम् अस्ति चेत् यत्किमपि प्रमाणं प्रबलमेव भविष्यति। परीक्षितं प्रमाणम् इतर अपरीक्षित अपेक्षया बलवत्। प्रकृतस्थले प्रत्यक्षं परीक्षितम्, अतः तस्य परीक्षितत्वादेव प्राबल्यं, न तु जात्या। प्रत्यक्षत्वेन प्राबल्यं नास्ति, परीक्षितत्वेन प्राबल्यं वर्तते। तदेव उच्यते अपरीक्षितप्रत्यक्षं हि परीक्षित अनुमानापेक्षया दुर्बलम्। इदमपि अन्यत्र दृष्टमस्ति अस्माभिः। नीलं नभः इति प्रत्यक्षज्ञानम्, किन्तु परीक्षायां क्रियमाणायां नभसः नीरूपत्वम् अवगम्यते। नभसि रूपं नास्ति इति तु अनुमानेन अवगतम्। पश्यन्तु कीदृशं स्थलम्। आदौ वह्न्यौष्ण्यप्रत्यक्षं वर्तते, वह्निशैत्यानुमानं वर्तते। अनयोः बलाबलविचारः क्रियते चेत् तत्र प्रत्यक्षस्य प्राबल्यम् अनुमानस्य दौर्बल्यं। कुतः? प्रत्यक्षम् अर्थक्रियासंवादी वर्तते इति कृत्वा। किन्तु नीलं नभः इति प्रत्यक्षं, नभः नीरूपं स्पर्शरहितद्रव्यत्वात् इति वा, नभः नीरूपं विभुत्वात् आत्मवत् इति अनुमानेन नभसि नीरूपत्वं रूपरहितत्वं साध्यते। नीलं नभः इति तु चक्षुषा गृह्यते। अत्र नीलं नभः इति प्रत्यक्षस्य अर्थक्रियासंवादोऽपि नास्ति। तत्र अन्यत् किमपि सहकारी श्रुतिः अपि नास्ति। आकाशे नैल्यं वर्तते इति श्रुतिः नास्ति, अर्थक्रियासंवादो नास्ति। तर्हि परीक्षायां क्रियमाणायां नभसि रूपं नास्ति इत्येव अवगन्तुं शक्यते। तर्हि तत्र नीलं नभः इति प्रत्यक्षं कीदृशम्? अपरीक्षितम्। नभसि रूपं नास्ति इति अनुमानेन बोधितं, तत्तु अर्थक्रियासंवादी इति कृत्वा तत्र अनुमानं प्रबलं। तर्हि सर्वदा प्रत्यक्षमेव प्रबलम् इत्यपि न वक्तव्यं, सर्वदा अनुमानमेव प्रबलम् इत्यपि न वक्तव्यं। परीक्षितस्य प्राबल्यम् इति समीचीनः पन्थाः अनुसरणीयो वर्तते इति वदन्ति। अपरीक्षितप्रत्यक्षं हि परीक्षित अनुमानापेक्षया दुर्बलम्। नीलं नभः इति प्रत्यक्षम् इव नभो नीरूपत्वानुमानापेक्षया। नभः नीरूपं विभुत्वात् आत्मवत्, नभः नीरूपं स्पर्शरहितद्रव्यत्वात् आत्मवत् इति अनुमानेन नभसः रूपरहितत्वं सिद्ध्यति। प्रत्यक्षेण तु नीलं नभः इति प्रतीयते। द्वयोर्विरोधे किं कर्तव्यं? परीक्षा कर्तव्या। अत्र प्रकृते अपरीक्षितं प्रत्यक्षम्, अतः दुर्बलम्। अनुमानं तु परीक्षितम्, अर्थक्रियासंवादी, अतः प्रबलम्। अतः किम्? अतः न सामान्यतो दृष्टमात्रेण सर्वसङ्करापत्तिः। सामान्यतो दृष्टमात्रेण, अत्र मात्रेण इति अंशस्य उपरि किञ्चित् स्ट्रेस् कर्तव्यमस्ति। तत्र साङ्ख्यकारिकादिकं यैः पठितमस्ति तैः इदं स्मर्तुं शक्यते। अनुमानं त्रिविधं, पूर्ववत् शेषवत् सामान्यतो दृष्टं चेति। यत्र कार्यकारणभावः ययोः वर्तते, तत्र क्वचित् कारणेन कार्यम् अनुमीयते, क्वचित् कार्येण कारणम् अनुमीयते। तर्हि तत्र पूर्ववत् शेषवत् इति। यत्र कार्यकारणभावो नास्ति तत्र सामान्यतो दृष्टमात्रेण अनुमानं क्रियते। सामान्यतो दृष्टमात्रेण इति तत्र न वक्तव्यं, सामान्यतो दृष्टं।
किन्तु अत्र सिद्धिकारैः किं पदं प्रयुक्तं सामान्यतो दृष्टमात्रेण इति। मात्रेण इत्यनेन किं सूच्यते अनुकूलतर्को नास्ति केवलं तत्र सामानाधिकरण्यं क्वचित् दृष्टम् अनुकूलतर्कः कदा लभ्यते सम्यक् अन्वयव्यतिरेकाभ्यां कार्यकारणभावः अवधृतः चेत् अनुकूलतर्कः झटिति लभ्यते किन्तु केवलं मिलित्वा मया एकवारं कुत्रचित् गृहीतं तावता तयोर्व्याप्तिः वर्तते इति कथं सामान्यतो दृष्टमात्रेण इत्युक्ते अनुकूलतर्करहितम् इति तत्र सूचितम् अस्ति। अतः सर्वसङ्करापत्तिर्नास्ति सर्वसङ्करापत्तिः इत्युक्ते असाङ्कर्येण व्यवहारः उपपादनीयः खलु सर्वं सङ्करितं कदाचित् अद्वैतिनः वदन्ति प्रत्यक्षं प्रबलम् इति नाम वह्न्यौष्ण्यप्रत्यक्षस्य कदाचित् प्राबल्यं वदन्ति किन्तु नीलं नभः इत्यत्र तु प्रत्यक्षस्य दौर्बल्यं वदन्ति तत्र कापि व्यवस्था नास्ति सर्वं सङ्करितं वर्तते इच्छानुसारेण व्यवहारं कुर्वन्ति इति नास्ति सर्वसङ्करापत्तिः न अस्माभिः विवेकेन व्यवस्था निर्धारयितुं शक्यते परीक्षितस्य प्राबल्यं स्वीकर्तव्यम् परीक्षा च सजातीय संवाद विसंवाद अभाव रूपा इति उपजीव्यत्वेन प्रत्यक्षस्य प्राबल्यं तन्निरासश्च इति प्रकरणे प्राक् प्रकरणमासीत् तस्मिन् प्रकरणे इदं जातमस्ति तदेव उच्यते अत्र अपरीक्षित प्रत्यक्षं हि परीक्षित अनुमानापेक्षया दुर्बलं नीलं नभः इति प्रत्यक्षम् इव नभो निरूपत्वानुमानापेक्षया अतः न सामान्यतो दृष्टमात्रेण सर्वसङ्करापत्तिः सामान्यतो दृष्टमात्रेण सर्वसङ्करापत्तिः इति न जातम् अन्तिमः प्रश्नः अस्ति एतदुपरि तर्हि इदानीं किं जातं तर्कसचिवम् अनुकूलतर्कः अस्ति चेत् अनुमानं प्रबलम् इति जातम् तत्र अनुमानस्य प्राबल्यं वक्तव्यं चेत् अनुकूलतर्कसाहित्यम् अपेक्षितम् इति खलु जातम् एवम् उच्यते चेदपि कश्चित् दोषः कः दोषः इत्युक्ते शशः शृङ्गवान् पशुत्वात् गोवत् इति अनुमानं कर्तुं शक्यते यतोहि शृङ्गित्वे किं तन्त्रं पशुत्वमेव तन्त्रमिति वक्तव्यम् अन्यत् किं शृङ्गित्वे गोत्वं तन्त्रमिति न वक्तुं शक्यते अजस्यापि शृङ्गो वर्तते शृङ्गित्वे अजत्वं तन्त्रमित्यपि न वक्तुं शक्यते गोः शृङ्गः वर्तते तर्हि शृङ्गित्वे तत्र पशुत्वमेव लाघवात् अन्यत् सर्वम् अन्यः कोऽपि धर्मः शृङ्गित्वे प्रयोजकत्वेन अस्माभिः उपन्यस्यते चेत् अननुगतः धर्मः सः भवति तर्हि अनुगतं किञ्चित् वक्तव्यं चेत् पशुत्वमेव तर्हि लाघवतर्कः वर्तते लाघवेन पशुत्वमेव अनुगतं शृङ्गित्वे प्रयोजकम् इति स्वीकर्तव्यं तर्हि लाघवतर्कः वर्तते अतः किं जातम् अश्वः शशः शृङ्गवान् पशुत्वात् गोवत् इति अनुमानं कर्तुं शक्यते तर्हि इदानीं किं जातं प्रत्यक्षबाधः न प्रष्टव्यः कुतः तर्कसहकृतम् अनुमानं प्रबलम् इति खलु अस्माभिः चिन्तितमस्ति इति पूर्वपक्षिभिः आक्षिप्यते ननु एवम् उच्यते चेत् इत्युक्ते तर्कसहकृतम् अनुमानं प्रत्यक्षापेक्षया बलवत् इति उच्यते चेत् ननु एवं पशुत्वेन शृङ्गानुमानमपि स्यात् भोः पशुत्वेन शृङ्गानुमानं स्यात् इति सम्यक् किन्तु अनुकूलतर्कः कः अस्ति लाघवात् पशुत्वमेव शृङ्गवत्वे तन्त्रं लाघवतर्को वर्तते शृङ्गवत्वे किं तन्त्रम् इति पश्यन्तु येषु पशुषु शृङ्गं वर्तते तेषु अनुगतः धर्मः कः अस्ति न गोत्वं न वाजत्वं पशुत्वमेव तर्हि पशुत्वमेव लघुभूतं वर्तते इति लाघवात् पशुत्वमेव शृङ्गवत्वे तन्त्रं न तु तद्विशेषगोत्वादिकम् अननुगतत्वेन गौरवात् इति एतत् तर्कसध्रीचीनत्वेन अनुमानस्य प्रत्यक्षापेक्षया प्राबल्यम् तर्हि प्रत्यक्षेण अश्वे शृङ्गो नास्ति इति अवगम्यते अनुमानेन अश्वशृङ्गवान् इति अवगम्यते अनुमाने तर्कसाहित्यमपि वर्तते तर्कसहकृतम् अनुमानं प्रत्यक्षापेक्षया प्रबलम् इति त्वया उक्तं तर्हि प्रकृते पशुत्वेन शृङ्गानुमानं स्यात् इति पश्यन्तु एतत् तर्कसध्रीचीनत्वेन प्रत्यक्षापेक्षया प्राबल्यात् इत्युक्ते अनुमानस्य प्रत्यक्षापेक्षया प्राबल्यात् किमर्थम् अनुकूलतर्कसाचिव्यमेव हि अनुमाने बलम् अनुमानस्य इतरप्रमाणापेक्षया कीदृशं बलं वर्तते किमर्थं प्राबल्यम् अनुकूलतर्कसहकृतत्वं वर्तते इति इदमेव खलु बलम् अनुकूलतर्कसाचिव्यम् अनुकूलतर्कसहकृतत्वम् इदमेव अनुमानस्य बलं प्रकृते अस्मिन् अनुमाने तद्बलं वर्तते तर्हि एतादृशः लाघवतर्कः स्वीक्रियते चेत् पुनरपि सर्वसङ्करापत्तिः इति
एवञ्च येन केनचित् सामान्यधर्मेण सर्वत्र यत्किञ्चित् अनुमातुं शक्येत इति पुनरपि सर्वसङ्करापत्तिः इति उच्यते। एवञ्च येन केनचित् सामान्यधर्मेण सर्वत्र यत्किञ्चिदनुमेयं लाघवतर्कसाचिव्यस्य सत्त्वात् तावता एव प्रत्यक्षबाधकत्वात् इति व्यावहारिकी अपि व्यवस्था न स्यात्। इदानीं पश्यन्तु, अत्र अश्वः शृङ्गवान् पशुत्वात् गोवत् इत्यत्र प्रत्यक्षबाधं विहाय अन्यः कोऽपि दोषो नास्ति। तर्हि प्रत्यक्षबाधा इति वक्तव्यं चेत् प्रत्यक्षस्य प्राबल्यं खलु अपेक्षितं, किन्तु इदानीम् अनुकूलतर्कः अनुमानस्य सहकारित्वेन लब्धः इति कृत्वा अनुमानमेव प्रबलं जातम्। अनुमानं यत्र प्रबलं तत्र प्रत्यक्षेण बाधा आशङ्का अपि कर्तुं न शक्यते। तर्हि प्रत्यक्षबाधो नास्ति, तर्हि इदम् अनुमानम् अत्यन्तं समीचीनम् इत्येव वक्तव्यं त्वयापि, अन्या का गतिः अस्ति। न हि अत्र प्रत्यक्षबाधाद् अन्यो दोषः अस्ति। यदि कश्चित् दोषः निरूपणीयः तर्हि प्रत्यक्षबाधः निरूपणीयः, किन्तु प्रत्यक्षं दुर्बलमित्युच्यते। प्रत्यक्षं दुर्बलमित्युक्ते अनुमानस्य बाधकमेव न, तर्हि प्रत्यक्षबाधा इति कथम् उद्भावयितुं शक्यते इति प्रश्नः। अत्र यत् समाधानम् उक्तमस्ति तत् सर्वैः नाम अत्यन्तं स्मरणीयः अंशः अस्ति। एतादृशस्थले किं क्रियताम्? पश्यन्तु, प्रत्यक्षापेक्षया तर्कसहकृतम् अनुमानं प्रबलमिति स्वीक्रियते चेत् का स्थितिः? अत्र अनुमानेन अश्वस्य शृङ्गवत्वं सिद्ध्येदिति, किन्तु प्रत्यक्षेण न दृश्यते खलु शृङ्गम् इत्युक्ते कोऽपि क्लेशो नास्ति। प्रत्यक्ष अयोग्यशृङ्गं सिद्ध्यति इति स्वीक्रियताम्। प्रत्यक्ष अयोग्यशृङ्गम्, अश्वस्य शृङ्गवत्वम् अनेन अनुमानेन सिद्ध्यति, किन्तु तच्छृङ्गं प्रत्यक्षेण न दृश्यते खलु। कुतः? प्रत्यक्ष अयोग्यं शृङ्गमेतदनुमानेन सिद्धम् इति त्वयापि स्वीकर्तव्यमापतति, मयापि स्वीकर्तव्यमापतति। इदानीं कः क्लेशः इत्युक्ते, पश्यन्तु, यद्यपि दृष्टान्ते प्रत्यक्ष अयोग्यशृङ्गं नास्ति, अहं तन्न वदामि यत् साध्यमेव परिवर्तयामः। अनुमानप्रयोगः एतादृशः एव, अश्वः शृङ्गवान् पशुत्वात् गोवत् इति। अश्वः अदृश्यशृङ्गवान् इति मया न उक्तम्, किन्तु यदा मया पर्वतः वह्निमान् धूमात् महानसवति इति उच्यते, सः सिद्ध्यन् वह्निः पर्वतीयः एव सिद्ध्यति। तत्र पर्वतः पर्वतीयवह्निमान् इति साध्यनिर्देशस्य अपेक्षा नास्ति। व्यापकतावच्छेदकं पर्वतीयवह्नित्वम् इति नास्ति, वह्नित्वमेव व्यापकतावच्छेदकं। तथापि सिद्ध्यन् वह्निः पर्वतीयः एव सिद्ध्यति, यतोहि अपर्वतीयस्य वह्नेः तत्र बाधो वर्तते। तद्वत् प्रकृतेऽपि यद्यपि मया अनुमानं क्रियते अश्वः शृङ्गवान् पशुत्वात् गोवत्, तथापि सिद्ध्यत् शृङ्गं प्रत्यक्ष अयोग्यं सिद्ध्येत्, यतोहि प्रत्यक्षबाधः तु तत्र वक्तुं न शक्यते इति स्थितिः। इदानीं पश्यन्तु, आवयोः पुरतः अयं प्रश्नः अस्ति। यदि एतादृशम् अनुमानं क्रियेत, यदि अश्वे प्रत्यक्ष अयोग्यं शृङ्गं साधयितुम् इदम् अनुमानं क्रियते, तर्हि द्वैतिभिः अपि अस्य निराकरणं कर्तव्यम्, अद्वैतिभिः अपि अस्य निराकरणं कर्तव्यम्। किं क्रियताम् इत्युक्ते अन्ततो गत्वा लाघवतर्कः असमीचीनः इति वक्तव्यं। सः तर्कः एव न इति त्वयापि वक्तव्यं, मयापि वक्तव्यं। तर्हि केवलं तर्कः कश्चित् वर्तते इति न, सत्तर्कः भवेत्। तर्काभाससहकृतम् अनुमानं प्रबलं न, सत्तर्कसचिवम् अनुमानं। प्रकृते लाघवतर्कः त्वया उक्तः, लाघवतर्कः अकिञ्चित्करः। प्रमाणबाधे लाघवतर्कः अकिञ्चित्करः इति नवीनैः नैयायिकैः प्राधान्येन दीर्घिकारैः बहुधा निरूपितम् इति टीकादिषु लिखितम् अस्ति। तथा च किं जातम्? अयोग्यशृङ्गादिसाधने प्रत्यक्षबाधस्य असम्भवेन तत्र व्याप्तिग्राहकतर्केषु आभासत्वस्य त्वयापि वक्तव्यत्वेन, त्वया पूर्वपक्षिणापि अस्य अनुमानस्य खण्डनं कर्तव्यं चेत् तर्कः समीचीनः नास्ति इत्येव वक्तव्यं। यतोहि प्रत्यक्षबाधा वक्तुं न शक्यते। अप्रत्यक्ष अयोग्यं शृङ्गं सिद्ध्यति इति मया उच्यते चेत् प्रत्यक्षबाधितम् इति वक्तुमेव न शक्यते। शृङ्गं नास्ति इति प्रत्यक्षेण वक्तव्यं खलु, किन्तु प्रत्यक्ष अयोग्यं शृङ्गं तत्र अश्वे सिद्ध्यति इत्युक्ते प्रत्यक्षबाधः वक्तुं न शक्यते। तर्हि त्वयापि सः तर्कः समीचीनः नास्ति इत्येव वक्तव्यं। तर्हि मयापि तदेव उच्यते, तर्कः समीचीनः नास्ति इति। लाघवतर्कः इति महान् कोऽपि तर्को नास्ति। प्रमाणबाधे लाघवस्य अकिञ्चित्करत्वं बहुधा शास्त्रकारैः स्वीकृतं वर्तते। तर्हि किं कीदृशं स्थलम् इत्युक्ते अस्माभिः इदं प्रागपि दृष्टं, यत्रोभयोः समो दोषः परिहारोऽपि तादृशः। तर्हि त्वया यदुत्तरं वक्तव्यं तदेव मयापि वक्तव्यम् अत्र उत्तरं। तर्कः समीचीनो नास्ति, अतः तादृशस्थले
पशुत्वेन शृङ्गानुमानं न भवति इति वक्तव्यं। पश्यन्तु, अयोग्यशृङ्गादिसाधने प्रत्यक्षबाधस्य असम्भवेन तत्र व्याप्तिग्राहकतर्केषु आभासत्वस्य, व्याप्तिग्राहकतर्कः आभासः, व्याप्तिग्राहकतर्के आभासत्वं त्वयापि वाच्यं, व्याप्तिग्राहकतर्केषु आभासत्वस्य त्वयापि वक्तव्यत्वेन व्यवस्थायाः उभयसमाधेयत्वात्, उभाभ्याम् आवाभ्यां मिलित्वा खलु अत्र व्यवस्था कर्तव्या। तर्हि आवाभ्याम् उभाभ्यामपि अत्र तर्कः समीचीनः नास्ति इत्येव वक्तव्यम्, अन्या गतिर्नास्ति। अयोग्यशृङ्गादिसाधने प्रत्यक्षबाधस्य असम्भवेन तत्र व्याप्तिग्राहकतर्केषु आभासत्वस्य त्वयापि वक्तव्यत्वेन व्यवस्थायाः उभयसमाधेयत्वात्। तथा च किं जातं, केवलं तर्कसहकृतम् अनुमानं प्रबलमिति मास्तु, किन्तु सत्तर्कसचिवम् इति वेदान्तिनां विवक्षा अस्ति। न हि तर्काभाससध्रीचीनम् अनुमानं प्रमाणमिति केनाप्यभ्युपेयते। तर्काभाससहकृतम् अनुमानं प्रबलं वा प्रमाणं वा इति अस्माभिः नाङ्गीक्रियते, अस्माभिः न केनापि नाङ्गीक्रियते। न हि तर्काभाससध्रीचीनं सचिवं सहकारी इत्यर्थः। इदं पदं परिभाषादौ अपि आगतम् अस्ति। न हि तर्काभाससध्रीचीनम् अनुमानं प्रमाणमिति केनाप्यभ्युपेयते, अतः उपपन्नं सत्तर्कसचिवम् अनुमानं प्रत्यक्षस्य बाधकम् इति। सत्तर्कसचिवम् अनुमानं चेत् तत् प्रत्यक्षस्य बाधकं भवति। प्रकृते अस्माभिः यः अनुकूलतर्कः पश्चात् वक्ष्यते सः तत् सत्तर्कः वर्तते। इत्युक्ते तर्काभासो न वर्तते, सत्तर्कसचिवं मिथ्यात्वानुमानं सत्त्वग्राहि प्रत्यक्षस्य बाधकं भवति इति प्रत्यक्षस्य अनुमानबाध्यत्वसिद्धिः इति एकं लघु प्रकरणं। श्वः अपि एकं दिनं वर्तते, अग्रिमम् एव प्रकरणं पश्यामः, प्रत्यक्षस्य आगमबाध्यत्वं। यद्यपि सर्वांशेन प्रकरणस्य समाप्तिर्न भवति, किन्तु एकः पूर्वपक्षघट्टः श्वः कक्षायाम् अस्माभिः द्रष्टुं शक्यते। अग्रिमस्य विचारस्य तु पश्चात् कदाचित् आलोचनं कर्तव्यम्। इदं तु अवश्यं वदामि, श्वः इदम् अग्रिमं प्रकरणं पूर्णं तु न समाप्यते, किन्तु एकस्य पूर्वपक्षग्रन्थस्य सिद्धान्तस्य च तत्र अध्ययनं श्वः कुर्मः। तर्हि अद्य कोऽपि प्रश्नः अस्ति चेत् अवश्यं प्रष्टुं शक्यते, अन्यथा अद्यापि वस्तुतः 5 निमेषाः अवशिष्टाः। किन्तु अस्तु, एकं प्रकरणं सम्यक् एव जातमस्ति। प्रश्नाः सन्ति चेत् अवश्यं प्रष्टव्याः, अन्यथा मङ्गलं कुर्मः। प्रश्नः न सन्ति महोदय। अस्तु अस्तु अस्तु, तर्हि समापयामः। मायाकल्पितमात्रता मुखमृषाद्वैतप्रपञ्चाश्रयः सत्यज्ञानसुखात्मकश्रुतिशिखोत्थाखण्डधीगोचरः मिथ्याबन्धविधूननेन परमानन्दैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।